ओम अस्मत्परमेभ्यो नमः। ओम अस्मत्सर्वगुरुभ्यो नमः। लक्ष्मीनाथ कृपावलब्धमहती श्रीपाञ्चरात्रागमान् तत्तद्वैदिकतान्त्रिकः प्रणयिनः पूज्या विलासाश्रयान् भारद्वाजवतौपगायन सुधी शाण्डिल्यमौञ्ज्यायनान् पंचऋषीन् सह कौशिकान् कुलगुरून् वंदे महायोगिनः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। हरिः ओम तत्सत्। श्री गोविंद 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 अस्य श्री भगवतः महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि षष्ठी संवत्सराणां मध्ये श्री शोभकृन्नाम संवत्सरे उत्तरायणे शिशिर ऋतौ माघमासे शुक्लपक्षे नवम्यां शुभतिथौ भानुवासरयुक्तायां रोहिणी नक्षत्रयुक्तायां श्री विष्णुयोग श्री विष्णुकरण शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायां अस्यां नवम्यां शुभतिथौ श्री भगवतः श्री वासुदेवस्य दिव्याज्ञया श्री वासुदेव प्रीत्यर्थम अस्य देवदेवस्य भगवतो वासुदेवस्य श्री भूमनीला गोदा पद्मावती नायिका समेत श्री श्रीनिवास स्वामी सन्निधौ अस्याः देवदेव्याः भगवत्याः श्री पद्मावती नायक्याः प्रीत्यर्थम राजराष्ट्राभिवृद्ध्यर्थम लोकक्षेमार्थम वैवाहिक महोत्सव कर्मणि कल्याणोत्सवानिकी समर्पिंచుకున్న ఉభయదాతలు మీ గోత్రం పేరు నక్షత్రం మీ శ్రీమతి యొక్క పేరు నక్షత్రం రాశిని పిల్లల యొక్క పేరు నక్షత్రం రాశిని మనసులో స్మరించుకోవలసిందిగా కోరుచున్నాం. கல்யாணோத்சவத்துக்கு சமர்ப்பித்த உபயகாரர்கள் உங்கள் கோத்திரம் பேரு நட்சத்திரம், உங்கள் வீட்டில் அவங்களுடைய பேரு நட்சத்திரம், குழந்தைகளுடைய பேரு நட்சத்திரத்தை மனசில் நினைத்து கொள்ளும்படி கேட்டுக்கொள்கிறோம். ऐश्वर्यानाम् अभिवृद्ध्यर्थम धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम राजद्वारे सर्वकार्यानुकूल सिद्ध्यर्थम अरोगदरगात्र वज्र शरीरता सिद्ध्यर्थम पद्मावती श्रीनिवास स्वामी परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थम श्रीपांचरात्र भगवच्छास्त्रोक्त विधानेन कल्याण महोत्सवम् आचार्य मुखेन करिष्ये। श्री पद्मावती प्रीयताम प्रीयतां भगवती पद्मावती मंगलवाद्यम
भवति भवति विशालो विशालो भवति शाल इति विशालः व्यवसाययति व्यवसाययति भवति भवति व्यवसाययति व्यवसाययत्येवैव व्यवसाययति व्यवसाययत्येव व्यवसाययति दिवि अवसाययति एवैनमेनमेवैवैनम् एनं प्राजापत्यं प्राजापत्यमेनमेनं प्राजापत्यं प्राजापत्यं कृष्णं कृष्णं प्राजापत्यं प्राजापत्यं कृष्णं प्राजापत्यमिति प्राजापत्यं कृष्णमा कृष्णं कृष्णमा लभेत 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 वृष्टिकामो वृष्टिकामो लभेत लभेत वृष्टिकामः वृष्टिकामः प्रजापतिः प्रजापतिर्वृष्टिकामो वृष्टिकामः प्रजापतिः वृष्टिकाम इति वृष्टिकामः प्रजापतिर्वै वै प्रजापतिः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वै वृष्ट्या वृष्ट्या वै वै वृष्ट्या आहा ईश ईशे वृष्ट्या वृष्ट्या ईशे ईशे प्रजापतिं प्रजापतिमीश ईशे प्रजापतिं प्रजापतिमेवैव प्रजापतिं प्रजापतिमेव प्रजापतिमिति प्रजापतिम् एव स्वेन स्वेनैवैव स्वेन स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन भागधेयेनोपोपभागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावत्युपोपधावति धावति स धावति धावति सः स एवैव स एव एवास्मा एवास्मा अस्मा एवैवास्मै अस्मै पर्जन्यं पर्जन्यमस्मा अस्मै पर्जन्यं पर्जन्यं वर्षयति वर्षयति पर्जन्यं पर्जन्यं वर्षयति वर्षयति कृष्णः कृष्णो वर्षयति वर्षयति कृष्णः कृष्णो भवति भवति कृष्णः कृष्णो भवति भवत्येतदेतद्भवति भवत्येतत् एतद्वै वा एतदेतद्वै वै वृष्ट्यै वृष्ट्यै वै वै वृष्ट्यै वृष्ट्यै रूपकं रूपं वृष्ट्यै वृष्ट्यै रूपं रूपकं रूपेण रूपेण रूपकं रूपकं रूपेण रूपेणैवैव रूपेण रूपेणैव एव वृष्टिं वृष्टिमेवैव वृष्टिं वृष्टिमवाव वृष्टिं वृष्टिमवाव अवरुन्धे रुन्धे वावरुन्धे रुन्धे शबलः शबलो रुन्दे रुन्दे सबलः शबलो भवति भवति शबलः शबलो भवति भवति विद्युतं विद्युतं भवति भवति विद्युतं विद्युतमेवैव विद्युतं विद्युतमेव विद्युतमिति विद्युतम् एवास्मा अस्मा एवैवास्मै जनयित्वा जनयित्वा स्मा अस्मै जनयित्वा जनयित्वा वर्षयति वर्षयति जनयित्वा जनयित्वा वर्षयति वर्षयत्यवा शृङ्गो वा शृङ्गो वर्षयति वर्षयत्यवा शृङ्गः वा शृङ्गो भवति भवत्यवा शृङ्गो वा शृङ्गो भवति भवति वृष्टिं वृष्टिं भवति भवति वृष्टिं वृष्टिमेवैव वृष्टिं वृष्टिमेव एवास्मा अस्मा एवैवास्मै अस्मा अस्मै यच्छति यच्छति नियच्छति यच्छतीति यच्छति वरुणकं सुशुभानकं सुशुभानं वरुणं वरुणकं सुशुभान शुभानमन्नाद्यमन्नाद्यकं सुशुभानकं सुशुभानमन्नाद्यम् अन्नाद्यन्ननाद्यमन्नाद्यन्नाद्यमित्यन्ना अद्यं नोपोपननोपानमत् अनमत्ससो नमदनमत्सः एतामेतागं सस एतां वारुणीं वारुणीमेतामेतां वारुणीं वारुणीं कृष्णां कृष्णां वारुणीं वारुणीं कृष्णां वशां वशां कृष्णां कृष्णां वशामपश्यत पश्यद्वशां वशामपश्यत् पश्यत्तान्तामपश्यत पश्यत्तां स्वायै स्वायैतान्तागस्वायै स्वायै देवतायै देवतायै स्वायै स्वायै देवतायै देवताया देवतायै देवताया लभता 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 लभत ततस्ततो लभत लभत ततः वै वै ततस्ततो वै वैतान्तां वै वैतां तमन्नाद्यमन्नाद्यन्तं तमन्नाद्यम् अन्नाद्यमुपोपान्नाद्यमन्नाद्यमुप अन्नाद्यमित्यन्नाद्यम् उपानमदनमदुपोपानमत् नमद्ययमनमदनमद्य यमलमलयमलम् अलमन्नाद्यायान्नाद्यायालमलमन्नाद्याय अन्नाद्याय सन्तगं सन्त
सन्तमन्नाद्यायान्नाद्याय सन्तम् अन्नाद्यायेत्यन्ना अद्याय सन्तमन्नाद्यमन्नाद्यगं सन्तगं सन्तमन्नाद्यम् अन्नाद्यन्ननान्नाद्यमन्नाद्यन्ना अन्नाद्यमित्यन्ना अद्यम् नोपनमेदुपनमेन्न नोपनमेत् उपनमेत्स स उपनमेदुपनमेत्सः उपनमेदित्युपनमेत् स एतामेतागं स एता एतां वारुणीं वारुणीमेतामेतां वारुणीं वारुणीं कृष्णां कृष्णां वारुणीं वारुणीं कृष्णां कृष्णां वशां वशां कृष्णां कृष्णां वशां वशामा वशां वशामा लभेत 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 वरुणं वरुणं लभेत लभेत वरुणं वरुणमेवैव वरुणं वरुणमेव एव स्वेन स्वेनैवैव स्वेन स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन भागधेयेनोपोपभागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन धावति धावत्युपोपधावति धावति स धावति धावति सः एवैव स एव एवास्मा अस्मा एवैवास्मै अन्नमन्नमस्मा अस्मा अन्नम् अन्नं प्रप्रान्नमन्नं प्रयच्छति यच्छति प्रयच्छति यच्छत्यन्नादोन्नादो यच्छति यच्छत्यन्नादः नाद एवैवान्नादोन्नाद एव नाद इत्यन्ना अधः एव भवति भवत्येवैव भवति कृष्णा कृष्णा भवति भवति कृष्णा कृष्णा भवति भवति कृष्णा कृष्णा भवति भवति वारुणी वारुणी भवति भवति वारुणी वारुणीः वारुणी वारुणीः येषैषा ह्येषा एषा देवतया देवतयैषैषा देवतया देवतया समृद्ध्यै समृद्ध्यै देवतया देवतया समृद्ध्यै समृद्ध्यै मैत्रं मैत्रगं समृद्ध्यै समृद्ध्यै मैत्रं समृद्ध्या इति समृद्ध्यै मैत्रग्श्वेतग्श्वेतं मैत्रं मैत्रग्श्वेतं श्वेतमा श्वेतज्ञ श्वेतमा लभेत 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 लभेद वारुणं वारुणं लभेद लभेद वारुण वारुणं कृष्णं कृष्णं वारुणं वारुणं कृष्णं कृष्णमपामपां कृष्णं कृष्णमपां अपाञ्च चापामपाञ्च औषधीनामोषधीनां च चौषधीनाम् ओषधीनां च चौषधीनामोषधीनां च सन्धौ सन्धौ च सन्धौ सन्धावन्नकामोन्नकामः सन्धौ सन्धावन्नकामः सन्धाविति सन्धौ अन्नकामो मैत्रीर्मैत्रीरन्नकामोऽन्नकामो मैत्रीः अन्नकाम इत्यन्नकामः मैत्रीर्वै वै मैत्रीर्मैत्रीर्वै वा ओषधय ओषधयो वा ओषधय ओषधयो वारुणीर्वारुणीरोषधय ओषधयो वारुणी वारुणीरापो वारुणीर्वारुणीरापः आपोपामपामाप आपोपा पाञ्चचापामपाञ्च खलु खलु च खलु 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 वै वै खलु खलु वै वा ओषधीनामोषधीनां वै वा ओषधीनाम् ओषधीनां च चौषधीनामोषधीनां च रसगं रसं च रसं रसमुपरसगं रसमुपा उपजीवामो जीवाम उपोपजीवामः जीवामो मित्रावरुणौ मित्रावरुणौ जीवामो जीवामो मित्रावरुणौ मित्रावरुणावेवैव मित्रावरुणौ मित्रावरुणावेव मित्रावरुणाविति मित्रावरुणौ एव स्वेन स्वेनैवैव स्वेन स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन भागधेयेनोपोपभागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन धावति धावत्युपोपधावति धावति तौ तौ धावति धावति तौ तावेवैव तौ तावेव एवास्मा अस्मा एवैवास्मै अस्मा अन्नमन्नमस्मा अस्मा अन्नम् अन्नं प्रप्रान्नमन्नं प्रयच्छतो यच्छतः प्रप्रयच्छतः यच्छतो
नादो यच्छतो नादः नाद एवैवान्नादोन्नाद एव नाद इत्यन्ना अदः एव भवति भवत्येवैव भवति भवत्यपामपां भवति भवत्यपाम् अपाञ्च च अपामपाञ्च चौषधीनामोषधीनाञ्च चौषधीनाम् ओषधीनाञ्च चौषधीनामोषधीनाञ्च सन्धौ च सन्धौ सन्धावा सन्धौ सन्धावा सन्धाविति सन्धौ आलभते लभत आलभते उभयस्योभयस्य लभते लभत उभयस्य उभयस्यावरुद्ध्या अवरुद्ध्या उभयस्योभयस्यावरुद्ध्यै अवरुद्ध्यै विशाखोऽवरुद्ध्या अवरुद्ध्यै विशाखः अवरुद्ध्या इत्यवरुद्ध्यै विशाखो यूपो विशाखो यूपः विशाख इति विशाखः यूपो भवति यूपो भवति भवति द्वे द्वे भवति द्वे द्वे हि द्वे हि द्वे इति द्वे एते हि ह्येते एते देवते एते देवते एते इत्येते देवते समृद्धि देवते समृद्धि देवते इति देवते समृद्ध्यै मैत्रं मैत्रगं समृद्ध्यै मैत्र समृद्ध्या इति समृद्ध्यै मैत्रग्श्वेतं मैत्रं मैत्रग्श्वेतम् श्वेतमा लभेत वारुणं लभेत वारुणं कृष्णं वारुणं कृष्णं ज्योगामयावि कृष्णं ज्योगामयावि यद्योगामयावि यत् योगामयावीति ज्योक आमयावि मैत्रो यद्यन्मैत्रः मैत्रो भवति मैत्रो भवति मित्रेण भवति मित्रेण मित्रेणैव अस्मा एवैवास्मै वरुणमस्मा अस्मै वरुणगं शमयति वरुणगं शमयति शमयति यत् वारुणो यद्यद्वारुणः वारुणः साक्षात् वरुणो साक्षादेवैव साक्षादेव साक्षादिति साक्षात् एनं वरुणपाशादेनमेनं वरुणपाशान् मुञ्जति वरुणपाशान् मुञ्जति वरुणपाशादिति वरुणपाशात् मुञ्चत्युत यदि यद्युतोत यदि यदीतासुरितासुः भवति तासुरितासुर्भवति तासुरितीता असुः भवति जीवति जीवत्येव देवा एवैव देवाः देवा वै पुष्टिं वै पुष्टिं पुष्टिन्न नाविन्दन् मिथुने तां मिथुने पश्यन् मिथुने समराधयन् सगं समराधयन् आराधयन्तौ तावराधयन्नराधयन्तौ वश्विनौ तौ तावश्विनौ अब्रूतामब्रूतामश्विनावश्विनावब्रूतामब्रूतामब्रूतामब्रूतामवयोः आवयोर्वै वा आवयोरावयोर्वै एषैषा वै वा एषा मामैषैषामामैतस्यां मामैतस्यां वदध्वमेतस्यां वदध्वमिति वदध्वमिति इति सासेति सा साश्विनोरश्विनो साश्विनो अश्विनोरेवैवाश्विनोरश्विनोरेव भवदेवैवा भवत् यो भवदभवद्यः पुष्टिकामो यो यः पुष्टिकामः पुष्टिकामः स्यात् पुष्टिका
पुष्टिकामस्यात् पुष्टिकाम इति पुष्टिकामः स्यात् स स्यात् स्यात् सः एतामेतागं स एता एतामाश्विनीमेतामेतामाश्विनी अश्विनी यमी यमी मा अश्विनी मा अश्विनी यमी यमीं वशां वशां यमीं यमीं वशां वशामा वशाम वशामा लभेत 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 अश्विनामश्विनौ भेतलभेताश्विनौ अश्विनामेवैवाश्विनामश्विनामेव स्वेन स्वेनैवैव स्वेन स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन भागधेयेनोपभागधेयेन भागधेयेनेति भागाधेयेन धावति धावत्युपोपधावति धावति तौ तौ धावति धावति तौ तवेवैव तौ एवास्मिन्नस्मिन्नेवैवास्मिन् अस्मिन् पुष्टिं पुष्टिमस्मिन्नस्मिन् पुष्टिं पुष्टिं धत्तो धत्तः पुष्टिं पुष्टिं धत्तः धत्तः पुष्यति पुष्यति धत्तो धत्तः पुष्यति पुष्यति प्रजया प्रजया पुष्यति पुष्यति प्रजया प्रजया पशुभिः पशुभिः प्रजया प्रजया पशुभिः प्रजयेति प्रजया पशुभिरिति पशुभिः आश्विनन्धोम्रललामन्धोम्रललाममाश्विनमा आश्विनन्धोम्रललाम धूम्रललामम धूम्रललामन् धूम्रललामम धूम्रललाममिति धूम्रललामम् आलभेत लभेत लभेत यो यो लभेत लभेत यः यो दुर्ब्राह्मणो दुर्ब्राह्मणो यो यो दुर्ब्राह्मणः दुर्ब्राह्मणः सोमगं सोमं दुर्ब्राह्मणो दुर्ब्राह्मणः सोमं दुर्ब्राह्मण इति दुः ब्राह्मणः सोमं पिपासेत् पिपासेत् सोमगं सोमं पिपासेत् पिपासेदश्विनावश्विनौ पिपासेत् पिपासेदश्विनौ अश्विनौ वै वा अश्विनावश्विनौ वै वै देवानां देवानां वै वै देवानां देवानाम सोमपाव सोमपो देवानां देवानाम सोमपो सोमपावास्तामास्ताम सोमपाव सोमपावास्ता सोमपावित्य सोमपो आस्तान्तौ तावा आस्तामास्तान्तौ पश्चा पश्चातौ तौ पश्चा पश्चा सोमपीठकं सोमपीठं पश्चा पश्चा सोमपीठं सोमपीठं सोमपीठगं सोमपीठं सोमपीठमिति सोमपीठं प्राप्नुतामाप्नुतां प्राप्नुताम् आप्नुतामश्विनावाप्नुतामाप्नुतामश्विनौ अश्विना वेदस्यैतस्याश्विना वश्विना वेदस्य एतस्य देवता देवतैतस्यैतस्य देवता देवता यो यो देवता देवतायः यो दुर्ब्राह्मणो दुर्ब्राह्मणो यो यो दुर्ब्राह्मणः दुर्ब्राह्मणः सोमगं सोमं दुर्ब्राह्मणो दुर्ब्राह्मणः सोमं दुर्ब्राह्मण इति दुः ब्राह्मणः सोमं पिपासति पिपासति सोमगं सोमं पिपासति पिपासत्यश्विनावश्विनौ पिपासति पिपासत्यश्विनौ अश्विनावेवैवाश्विनावश्विनावेव एव स्वेन स्वेनैवैव स्वेन स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन भागधेयेनोपोपभागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावत्युपोपधावति धावति तौ तौ धावति धावति तौ तावेवैव तौ तावेव एवास्मा अस्मा एवैवास्मै अस्मै सोमपीठकं सोमपीठमस्मा अस्मै सोमपीठं सोमपीठं सोमपीठगं सोमपीठं सोमपीठमिति सोमपीठं प्रयच्छतो यच्छत प्रयच्छतः यच्छत उपोपयच्छतो यच्छत उप उपैनमेनमुपोपैन एनगं सोमपीठः सोमपीठ एनमेनगं सोमपीठः सोमपीठो नमति नमति सोमपीठः सोमपीठो नमति सोमपीठ इति सोमपीठः नमति यद्यन्नमति नमति यत् धूम्रो धूम्रो यद्यद्धूम्रः धूम्रो भवति भवति धूम्रो धूम्रो भवति भवति धूम्रिमाणं धूम्रिमाणं भवति भवति धूम्रिमाणं धूम्रिमाणमेवैव धूम्रिमाणं धूम्रिमाणमेव एवास्मादस्मादेवैवास्मात्
अपहन्ति हन्त्यपापहन्ति हन्ति ललामो ललामो हन्ति हन्ति ललामः ललामो भवति भवति ललामो ललामो भवति भवति मुखतो मुखतो भवति भवति मुखतः मुखत एवैव मुखतो मुखत एव अस्मिन्नस्मिन्नेवैवास्मिन् तेजस्तेजोऽस्मिन्नस्मिन् तेजः तेजो दधाति दधाति तेजस्तेजो दधाति दधाति वायव्यं वायव्यं दधाति दधाति वायव्यं वायव्यङ्गो मृगङ्गो मृगं वायव्यं वायव्यङ्गो मृगमागो मृगङ्गो मृगमा मृगमिति गो मृग लभेत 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 यमजग्निवागं समजग्निवागं संयमजग्निवागं सम अजग्निवागं समभिषगं सेयुरभिषगं सेयुरजग्निवागं समजग्निवागं समभिषगं सेयुः अभिषगं सेयुरपूता पूताभिषगं सेयुरभिषगं सेयुरपूता अभिषगं सेयुरित्यभिषगं सेयुः अपूता वै वा अपूता पूता वै वायेतमेतं वै वायेत एतं वाग्वागेतमेतं वाग् वागृच्छत्यर्च्छति वाग्वागृच्छति ऋच्छति यं यमृच्छत्यर्च्छति यं यमजग्निवागं समजग्निवागं संयमजग्निवागं अजग्निवागं समभिषगं सञ्चभिषगं सञ्त्यजग्निवागं समजग्निवागं समभिषगं सन्ति अभिषगं सन्ति नाभिषगं सञ्चभिषगं सन्ति अभिषगं सन्तीत्यभिषगं सन्ति नैष एषो न नैषः नैष एष न नैषः एष ग्राम्यो ग्राम्य एष एष ग्राम्यः ग्राम्यः पशुः पशुर्ग्राम्यो ग्राम्यः पशुः पशुर्न पशुः पशुर्न नारण्य आरण्यो न नारण्यः आरण्यो यद्यदारण्य आरण्यो यत् गो मृगो यद्यद् गो मृगः गो मृगो न गो मृगो गो मृगो न मृग इति गो मृगः नेवे वननेव वैष एष इवे वैषः एष ग्रामे ग्राम एष एष ग्रामे ग्रामेण न ग्रामे ग्रामेण नारण्येरण्येन नारण्ये अरण्ये यञ्यमरण्ये अरण्ये यमजग्निवागं समजग्निवागं संयमजग्निवागं अजग्निवागं समभिषगं सञ्चभिषगं सञ्त्यजग्निवागं समजग्निवागं समभिषगं सन्ति अभिषगं सन्ति वायुर्वायुरभिषगं सञ्चभिषगं सन्ति वायुभिषगं सन्तीत्यभिषगं सन्ति वायुर्वै वै वायुर्वायुर्वै वै देवानां वै देवानां पवित्रं पवित्रं देवानां देवानां पवित्रं पवित्रं वायुं वायुं पवित्रं पवित्रं वायुं वायुमेवैव वायुं वायुमेव स्वेन स्वेनैवैव स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन भागधेयेनोपभागधेयेन भागधेयेनेति भागधेयेन धावति धावत्युपोपधावति धावति स धावति धावति सः एवैव स एव वैनमेनमेवैवैनम् एनं भवयति भवयत्येनमेनं पवयति पराची पराची पवयति पवयति पराची पराची वै वै पराची पराची वै एतस्मा एतस्मै वै वा एतस्मै एतस्मै व्युच्छन्ति व्युच्छन्त्येतस्मा एतस्मै व्युच्छन्ति व्युच्छन्ति विव्युच्छन्ति इव्युच्छन्ति व्युच्छन्तीति विउच्छन्ति व्युच्छत्युच्छति विव्युच्छति उच्छति तमस्तम उच्छत्युच्छति तमः पाप्मानं पाप्मानं तमस्तमः पाप्मानं पाप्मानमपापपाप्मानं पाप्मानमपाप्मानं प्रप्रपाप्मानं पाप्मानं प्रविशति विशति प्रप्रविशति यस्य यस्य विशति विशति यस्य अश्विनः अश्विने यस्य यस्य अश्विने अश्विने शस्यमाने शस्यमान अश्विन अश्विने शस्यमाने सस्यमाने सूर्यः सूर्यः सस्यमाने सस्यमाने सूर्यः यो न सूर्यः सूर्यो न नाविराविर्न नाविः आविर्भवति भवत्याविराविर्भवति भवति सौर्यगं सौर्यं भवति भवति सौर्यं सौर्यं बहुरूपं बहुरूपगं सौर्यगं सौर्यं बहुरूपं बहुरूपमा बहुरूपं बहुरूपमा बहुरूपमिति बहुरूपम् आलभेत लभेत लभेत तामुममुल्लभेत लभेतामु अमुमेवैवामुममुमेव एव स्वेन स्वेन
एवादित्यमादित्यमेवैवादित्यम् आदित्यग्स्वेन स्वेनादित्यमादित्यग्स्वेन स्वेन भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन भागधेयेनोपभागधेयेन भागधेयेनेति भागधेयेन धावति धावत्युपोपधावति धावति स धावति धावति सः एवैव स एव एवास्मादस्मादेवैवास्मात् अस्मात्तमस्तमोऽस्मादस्मात्तमः पाप्मानं पाप्मानन्तमस्तमः पाप्मानम् पाप्मानमपापपाप्मानं पाप्मानमपहन्ति अपहन्ति हन्त्यपापहन्ति हन्ति प्रतीचे प्रतीचे हन्ति हन्ति प्रतीचे प्रतीच्यस्मा अस्मै प्रतीचि प्रतीच्यस्मै अस्मै व्युच्छन्ति व्युच्छन्त्यस्मा अस्मै व्युच्छन्ति युच्छन्ति विव्युच्छन्ति इव्युच्छन्ति व्युच्छन्ति दिवि उच्छन्ति युच्छत्युच्छति विव्युच्छति उच्छत्यपापोच्छत्युच्छत्यपाप अपतमस्तमोपापतमः तमः पाप्मानं पाप्मानन्तमस्तमः पाप्मानं पाप्मानगो हते हते पाप्मानं पाप्मानगं हते हत इति हते इन्द्रं वो व इन्द्रमिन्द्रं वः विश्वतो विश्वतो वो विश्वतः तस्परि परि विश्वतो विश्वतस्परि परेन्द्रमिन्द्रं परिपरेन्द्रं नरो नर इन्द्रमिन्द्रन्नरः नरो मरुतो मरुतो नरो नरो मरुतः मरुतो यद्यन् मरुतो मरुतो यत् यद्धः यद्यद्धा अवो वो हः वः दिवो दिवो वो दिवः दिवो या दिवो दिवो या वो यावः शर्म शर्म वो शर्म शर्मेति शर्मा
आभा अम्भा रोचमाराजमान शोभन शोभमान कल्याणः ఇటి గుణవంతురాలు ఈ అలమేల్ మంగ గుట్టుగలదానికి కోరికే ఫలించును ఇటి గుణవంతురాలు ఈ అలమేల్ మంగ గుట్టుగలదానికి కోరికే ఫలించును ఇటి గుణవంతురాలు ఈ అలమేల్ మంగ గుట్టుగలదానికి కోరికే ఫలించును ఇటి గుణవంతురాలు ఈ అలమేల్ మంగ ఓరుపు గలదానికి పునరు దొరతనము నీరుపు గలదానికి నిండు సిరులు ఓరుపు గలదానికి పునరు దొరతనము నీరుపు గలదానికి నిండు సిరులు మీరతో నున్నదానికి మిక్కిలి కీర్తి కలుగు మీరతో నున్నదానికి మిక్కిలి కీర్తి కలుగు హారితనము దానికి పరులెల్లా చుట్టాలే హారితనము దానికి పరులెల్లా చుట్టాలే పరులెల్లా చుట్టాలే పరులెల్లా చుట్టాలే ఇట్టి గుణవంతురాలు ఈ అలమేల్ మంగ ఇట్టి గుణవంతురాలు ఈ అలమేల్ మంగ గుట్టుగలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈ అలమేల్ మంగ ప్రియము గలదానికి తినగొను సౌఖ్యములు నయము గలదానికి నమ్ము లోకము ప్రియము గలదానికి తినగొను సౌఖ్యములు నయము గలదానికి నమ్ము లోకము దయగలదానికి దైవమైన తోడవును దయగలదానికి దైవమైన తోడవును నియతి
దైవ్యకం సుకృతకం సుకృతం దైవ్యం దైవ్యంజనందైవ్యందైవ్యంజనం జనమితి జనం అగ్నిం మిత్రం यो दीक्षामतिरेचयति सप्ताहं प्रचलन्ति सप्तवैशीर्षण्या प्राणाः प्राणदीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा చూడరమ్మ సతులాల శోభాన పాడరమ్మ చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది కూడున్నది పతి చూడి కుడుతనాంచారి చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారి శోభాని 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 మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు శ్రీ మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి ఈ చూడి కుడుతనాంచారి సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి ఈ
చూడి కుడుతనాంచారే చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారీ. కలశాబ్ది కూతురట గంభీరాలకే మరుదు కలపలోకమాతయట దయమరియే మరుదు. కలశాబ్ది కూతురట గంభీరాలకే మరుదు కలపలోకమాతయట దయమరియే మరుదు. జలజనివా